ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। अद्य परिभाषेन्दुशेखरे पूर्वं हि अपवादाः अभिनिविशन्ते पश्चात् उत्सर्गाः इति प्रकल्प्य चापवादविषयं तत उत्सर्गः अभिनिविशते इति उपसंजनिष्यमाणनिमित्तोऽपि अपवादः उपसंजातनिमित्तमप्युत्सर्गं बाधते इति तिस्रः परिभाषाः आश्रित्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। दधति इत्यत्र अनुपपत्तिप्रदर्शनम्, लक्ष्यैकचक्षुष्काणामपि शास्त्रस्य आवश्यकता अस्ति इति प्रदर्शनम्, प्रकल्प्य इति पदस्य कैयटोक्त अर्थविवरणम्, भ्रष्टावसरन्यायपरिचयः, देवदत्त हन्तृहतन्यायपरिचयः इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। पूर्वस्मिन् पाठे बाध्य विशेषचिन्तायाः विषये तिस्रः परिभाषाः विचारिताः। ताः एताः सन्ति। पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति प्रथमा, मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति द्वितीया, अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति तृतीया इति तिस्रः परिभाषाः तत्र बाध्यविशेषचिन्तायाः सन्दर्भे विचारिताः सन्ति। ततः पूर्वं ज्ञाननाप्राप्तन्यायः विचारितः। तत्र अपवादशास्त्रस्य प्राबल्यम् अस्ति इति निरूपितम्। सम्प्रति अस्मिन् पाठे इदानीं कदाचित् अपवादशास्त्रं प्रबाध्य अन्तरङ्गशास्त्रं कदाचित् प्रवर्तेत। वस्तुतः परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति कथनात् अपवादशास्त्रस्यैव प्राबल्यं वक्तव्यं। परं क्वचित् स्थलेषु किञ्चित् वैलक्षण्यं दृश्यते इति इदानीं तद्विषये कश्चित् विचारः अत्र प्रस्तूयते। प्रथमतः एकम् उदाहरणं स्वीकृत्य वयं परिशीलयामः। दधति इति रूपनिष्पत्तिविषये सम्प्रति विचारः भवति। डुधायि धारणपोषणयोः इति धातुः जुहोत्यादिगणे अस्ति। अस्य कर्तरि लटि प्रथमपुरुष बहुवचने झि प्रत्यये सति धा झि इति भवति। इदानीम् अयं धातुः जुहोत्यादिगणे अस्ति इति पूर्वमेव उक्तं। कर्तरि शप् इत्यनेन अत्र शप् विकरणः आगच्छति। तस्य जुहोत्यादिभ्यः स्लुः इत्यनेन स्लु भवति। स्लु नाम लोप एव, परन्तु विशिष्य स्लु इति संज्ञा अत्र कृता। अतः अस्य विकरणस्य स्लु भवति। स्लौ इत्यनेन धातोः द्वित्वं भवति। द्वित्वे सति धा धा झि। इदानीं
दाधा इत्यस्य उभेभ्यस्तम् इति सूत्रेण शाष्टद्वित्वप्रकरणे ये द्वे विहिते तयोः अभ्यस्तसंज्ञा स्यात् इत्यनेन अत्र अभ्यस्तसंज्ञा अस्ति। अभ्यस्तसंज्ञायाः सत्वात् अदभ्यस्तात् इत्यनेन झिप्रत्ययस्य अदादेशः आगच्छति। केवल झकारस्य अत् भवति, इकारः अत्र अस्ति एव खलु, अतः मेलने अति इति भवति। धा धा अति इति स्थिते अभ्यासकार्याणि, अभ्यासे चर्चा, ह्रस्वः इत्यादिकं भवति चेत् तदानीं पूर्वखण्डे द इति भवति। द धा अति इति स्थिते इदानीं आतोलोपयिटि च इत्यनेन आकारस्य धातु धा घटक आकारस्य लोपे सति दध् अति मेलने दधति इति रूपं भवति। इदानीम् अत्र शङ्का क्रियते, यदा धा झि इत्यस्ति तस्याम् अवस्थायां झोन्तः इत्यनेन प्रत्ययावयवस्य झस्य अन्तादेशः स्यात् इत्यनेन अन्तादेशः प्राप्नोति। अन्तादेशः पूर्वोपस्थितनिमित्तकत्वेन अन्तरङ्गः भवति। कारणम् अदादेशः कर्तव्यः इति चेत् शपनन्तरं श्लु श्लु शपः श्लुः तस्य स्लौ तत्र स्लौ इत्यनेन द्वित्वे तदानीम् अभ्यस्तसंज्ञा भवति। अतः तावत्पर्यन्तं कुतः झि अस्ति, प्रत्ययावयवस्य झस्य अन्तादेशः स्यात् इति झोन्तः इति सूत्रेण बोध्यते। अतः अन्तरङ्गत्वात् अन्तादेशः प्रवर्तते चेत् तदानीं दधति इति रूपं न सिद्ध्यति खलु इति चेत् भवतु अन्तादेश अनन्तरमपि स्थानिवद्भावेन झिबुद्धिम् आनयामः। आनयामश्चेत् स्थानिवदादेशो अनल्विधौ आदेशः अदादेशः स्थानिवत् स्यात् झिवत् स्यात्। अतः झिवत् भवति चेत् अदादेशः अनन्तरं द्वित्वा अनन्तरम् अभ्यस्तसंज्ञा अनन्तरम् अदादेशः कर्तुं शक्यते खलु इति चेत् अत्र स्थानिवद्भावः वक्तुं न शक्यते। कुत इति चेत् अनल्विधौ इति तस्मिन्नेव सूत्रे निषेधः अस्ति। अल्विधौ स्थानिवद्भावः नास्ति इति। अत्र झुमात्रस्य अन्तादेशः क्रियते, अदादेशो वा भवतु अन्तादेशो वा झुमात्रस्य क्रियते, स च एकहल्वृत्ति धर्मः भवति। अतः अनल्विधौ इति निषेधात् स्थानिवद्भावेन अदादेशं प्रवर्तयितुं न शक्यते। अतः दधति इति रूपविषये इदानीम् अनुपपत्तिः अस्त्येव इति चेत् तस्मिन् सन्दर्भे इयं परिभाषा आरब्धा। पूर्वं हि अपवादाः अभिनिविशन्ते पश्चात् उत्सर्गाः इति। पूर्वं हि अपवादाः अभिनिविशन्ते, अभिनिविशन्ते इत्यस्य बुद्ध्यारूढाः भवन्ति इत्यर्थः। पूर्वम् अपवादाः अस्माकं बुद्धौ आरूढाः भवन्ति। इदानीं कुत्रचित् किमपि कार्यं कर्तव्यं चेत् अत्र अपवादशास्त्रं किमपि नास्ति खलु इति पूर्वं विचिन्त्य तदनन्तरम् अपवादशास्त्रं किमपि नास्ति चेत् उत्सर्गः तत्र प्रवर्तते। यदि अपवादशास्त्रं किमपि अस्ति चेत् तत्र उत्सर्गशास्त्रं न प्रवर्तयामः। अत्र प्रकृते दधति इत्यत्र अयं धातुः जुहोत्यादिगणे अस्ति भो। अतः
कस्मिंश्चित् काले अवश्यम् अत्र शपः स्लु भवति। स्लु भवति चेत् स्लौ इत्यनेन द्वित्वं भवति चेत् अस्य अभ्यस्तसंज्ञा भवति। अतः अभ्यस्तसंज्ञाप्रयुक्तकार्यं किमपि अस्ति वा इति चेत् अदभ्यस्तात् इति सूत्रम् अस्माकं बुद्ध्यारूढं भवति। अतः अदभ्यस्तात् इत्यनेन अत्र अदादेशः कर्तव्यः इति मत्वा अत्र इदानीम् अन्तादेशः न प्रवर्तते इति। अस्तु, एतत् सर्वं कस्य इति चेत् यस्य सिद्धरूपविषयकज्ञानमस्ति तस्य। ये शास्त्रे यद्यपि सूत्राण्येव सन्ति, लोके तु पदान्येव सन्ति। यः पदं जानाति तद्विषये एतद् वक्तुं शक्यते। सः दधति इत्येव रूपं भवति इति यस्य ज्ञानमस्ति तस्य विषये अस्तु अत्र अदादेशः भवति भो इत्याशयेन सः इदानीम् अन्तादेशं न करोति। शास्त्रं लोक उपयोगविषये तत्र केचन लक्ष्यैकचक्षुष्काः भवन्ति, केचन लक्षणैकचक्षुष्काः भवन्ति। लक्ष्यैकचक्षुष्काः लक्ष्यं जानन्ति, एवं सिद्धं रूपं भवति इति सिद्धरूपविषयकज्ञानं तेषाम् अस्ति। अतः तेषां विषये एषा अनया परिभाषया अत्र लक्ष्यसंस्कारः कर्तुं शक्यते इति। अतः इयं परिभाषा लक्ष्यैकचक्षुष्काणां विषये प्रवर्तते इति निश्चीयते। तदनन्तरम् अस्तु अत्र प्रथमतः अन्तादेशः न प्रवर्तते भो। कुत इति चेत् अत्र अपवादस्य अवकाशः कल्पनीयः इति। अपवादस्य अत्र अवकाशः कल्पनीयः इति चेत् अपवादो यद्यन्यत्र चरितार्थः तर्हि अन्तरङ्गेण बाध्यते इति परिभाषा अस्ति। अपवादशास्त्रस्य यदि अन्यत्र चारितार्थ्यमस्ति चेत् तदानीम् अत्र अन्तरङ्गेण अपवादशास्त्रं बाध्यते इति वक्तुं शक्यते। इति चेत् तया परिभाषया अत्र व्यवस्था कर्तुं न शक्यते। कुत इति चेत् यत्र अदादेशः प्राप्नोति तत्र सर्वत्र अन्तादेशः प्राप्नोत्येव। अन्तादेश अप्राप्तिविषये अदादेशस्य चारितार्थ्यमेव नास्ति। अतः अपवादो यद्यन्यत्र चरितार्थः तर्हि अन्तरङ्गेण बाध्यते इति न्यायस्य अत्र विषयः नास्ति इति निश्चीयते। अतः अवश्यम् अनया परिभाषया अत्र व्यवस्था कर्तव्या इति निश्चितम्। एषा परिभाषा लक्ष्यैकचक्षुष्काणां विषये इत्युक्तम्। वस्तुतः लक्ष्यैकचक्षुष्काणां शास्त्रस्य आवश्यकता नास्ति। शास्त्रं किमर्थम् इति चेत् लक्ष्यसंस्कारार्थम्। ये तावत् लक्ष्यं न जानन्ति, ये तावत् लक्ष्यं न जानन्ति तेषां कृते एवं रीत्या अत्र पदं भवति, लक्ष्यम् एवं भवति इति बोधयितुं शास्त्रम् आवश्यकम्। अतः शास्त्रं लक्षणैकचक्षुष्काणां विषये शास्त्रम् आवश्यकम्। लक्षणं नाम सूत्रं। लक्षणं चक्षुः येषां ते लक्षणैकचक्षुष्काः। लक्ष्यं चक्षुः येषां ते लक्ष्यैकचक्षुष्काः। लक्ष्यैकचक्षुष्काः ये सन्ति तेषां तु शास्त्रम् आवश्यकं वा इति एकः संशयः उदेति। कारणं लक्ष्य अवगमनार्थं खलु शास्त्रं। तच्च लक्ष्यं साक्षात् तैः ज्ञातमेव।
अतः तेषां कृते शास्त्रस्य आवश्यकता नास्ति इति भाति। परन्तु वस्तुतः तेषामपि शास्त्रज्ञानम् आवश्यकमेव इति ग्रन्थकारः वदति। लक्ष्यैकचक्षुष्कस्तु तत्तच्छास्त्रपर्यालोचनं विनापि अपवादविषयं परित्यज्य उत्सर्गेण लक्ष्यं संस्करोति। तस्यापि शास्त्रप्रक्रिया स्मरणपूर्वकप्रयोगे एव धर्मोत्पत्तेः इति मूलकारस्य पंक्तिः। तत्तच्छास्त्रपर्यालोचनं विनापि, इदानीम् अत्र अन्तादेशः भवति वा अदादेशो भवति वा इति शास्त्रपर्यालोचनं विनापि अपवादविषयं परित्यज्य अपवादस्य यः विषयः अस्ति तं विषयं परित्यज्य उत्सर्गेण लक्ष्यं संस्करोति। नाम अपवादस्य यत्र अवकाशः भवति तादृशस्थलेषु अपवादशास्त्रस्य अत्र अवश्यं तत्र भागं कल्पयित्वा तत् परित्यज्य उत्सर्गेण लक्ष्यं संस्करोति। यथा इदानीम् अत्रैव दधति इति विषये स्वीकुर्मश्चेत् अत्र अपवादशास्त्रमस्ति अदभ्यस्तात् इति। अदभ्यस्तात् इत्यस्य यत्र अवकाशः भवति तादृशम् अवकाशं परित्यज्य तद्भिन्नस्थले एव उत्सर्गस्य झोन्तः इति सूत्रस्य प्रवृत्तिः भवति इति उत्सर्गेण लक्ष्यं संस्करोति। लक्ष्यैकचक्षुष्काणामपि शास्त्रप्रक्रिया स्मरणपूर्वकप्रयोग एव धर्मोत्पत्तेः। तेषामपि शास्त्रप्रक्रिया स्मरणपूर्वकप्रयोगेणैव धर्मोत्पत्तिः भवति इति उच्यते। अत एव एकः शब्दः सम्यक् ज्ञातः शास्त्रान्वितः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इति श्रुतिरपि शास्त्रपूर्वकप्रयोग एव कर्तव्यः इति बोधयति। यद्यपि योगिनः सामान्यतः अन्यथा कार्याणि न कुर्वन्ति, शास्त्रपूर्वकम् एव ते कार्याणि कुर्वन्ति। किमपि मम अनेन कार्येण प्रयोजनं भवति, अनेन कार्येण प्रयोजनं नास्ति इति तथा विचिन्त्य ते कार्याणि न कुर्वन्ति। तेषामपि अवश्यं कर्मभ्यः अवश्यं किञ्चित् धर्मोत्पत्तिः भवेदेव। तच्च धर्मोत्पत्तिः अवश्यं शास्त्रप्रक्रिया स्मरणपूर्वकेणैव ते साधयन्ति। पुनः महाभाष्ये पश्पशायामेव उक्तं धर्मोत्पत्तिः शास्त्रप्रक्रिया स्मरणादेव भवति। एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इति शास्त्रप्रयोगे एव धर्मः इति तत्र भाष्येपि सूचितमस्ति। अतः लक्ष्यैकचक्षुष्काणामपि शास्त्रम् आवश्यकमेव। प्रकल्प्य च अपवादविषयं तत उत्सर्गः अभिनिवेशते इति लक्ष्यैकचक्षुष्काणां विषये परिभाषायाः स्वरूपं परिभाषेन्दुशेखरे लिखितमस्ति। प्रकल्प्य इत्यस्य परित्यज्य इत्यर्थः, अभिनिविशते इत्यस्य प्रवर्तते इत्यर्थः। लक्षणैकचक्षुष्कः सर्वत्र प्राप्तस्य उत्सर्गस्य बुद्ध्यारूढेन अपवादेन विषयविशेषेण निवृत्तिं सम्पाद्य अविषये उत्सर्गेण लक्ष्यं संस्करोति। यथा आद्गुणः वृद्धिरेचि, अनयोः विषये इदानीं प्रकृते रमा ईशः इति लक्ष्ये वृद्धिरेचि इत्यस्य प्राप्तिः नास्ति। अतः वृद्धिरेचि इत्यस्य अविषये स्थले आद्गुणः इत्यस्य प्रवृत्तिः भवति। लक्ष्यैकचक्षुष्कः अपवादशास्त्र
पर्यालोचनम् अंतरापि अपवाद विषयं परित्यज्य तदविषयं तत्तल्लक्ष्यम् उत्सर्गेण संस्करोति। अतः तस्यापि शास्त्रप्रक्रियास्मरणम् अस्त्येव। अवश्यं शास्त्रप्रक्रियास्मरणेनैव कार्यं लक्ष्यैकचक्षुष्कैरपि कर्तव्यम्। इदानीम् एवं रीत्या परिभाषाद्वयम् अस्माकं पुरतः इदानीं सन्ति। परिभाषाद्वयमस्ति। तत्र अनयोः द्वयोः न्याययोः समानविषयत्वं प्रातिपदिकार्थसूत्रभाष्येण ज्ञायते। प्रातिपदिकार्थसूत्रभाष्येण अनयोः द्वयोः न्याययोः समानविषयत्वं ज्ञायते। यद्यपि लक्ष्यैकचक्षुष्काणां विषये एकः न्यायः, लक्षणैकचक्षुष्काणां विषये अपरः न्यायः इत्युक्तं, तथापि तयोः द्वयोः अत्र प्रातिपदिकार्थसूत्रे भाष्ये समानविषयत्वं बोध्यते। तथा हि तत्र न तावदत्र कदाचित् तिङादेशो भवति अपवादौ तावत् शत्रुशानचौ प्रतीक्षते इति। इदानीं क्वचित् स्थले धातोः लकारः कृतः। लकारे सति तत्र तिङादेशः प्राप्नोति, शत्रुशानचौ प्राप्नुतः। यतोहि शत्रुशानचौ अपि लस्थाने एव विहितौ। अतः तिङादेशः कर्तव्यो वा, शत्रुप्रत्ययो वा, शानच् प्रत्ययो वा कर्तव्यो वा इति सन्देहे सति तदानीम् अत्र अपवादौ तावत् शत्रुशानचौ प्रतीक्षते इति भाष्यकारेण उक्तम्। यदि द्वयोः न्याययोः भिन्नार्थत्वं स्यात् तदा उपसंहारद्वयं कुर्यात्। अपवादौ तावत् शत्रुशानचौ प्रतीक्षते इति एकमेव समाधानं भाष्यकारेण उक्तम्। यदि अनयोः द्वयोः न्याययोः भिन्नार्थत्वं स्यात् तदा उपसंहारद्वयं कुर्यात्। तस्मात् द्वयोः फलतः ऐक्यमेव इति भाष्यकारस्य आशयः। ते तावत् लक्ष्यैकचक्षुष्काः लक्ष्यं ज्ञात्वा तदाधारेण अत्र सूत्राणि प्रवर्तयन्ति। लक्षणैकचक्षुष्कः यः भवति सोऽपि अस्य सूत्रस्य किमपि अपवादसूत्रमस्ति वा इति विचिन्त्य अपवाद अविषये उत्सर्गं करोति। तद्भिन्नस्त अपवादविषये अपवादशास्त्रेण लक्ष्यं संस्करोति इति। एवञ्च अपवादविषयत्वं कथञ्चित् ज्ञात्वा तत्र स्वबुद्धिं निवर्त्य ततः अन्यत्र उत्सर्गशास्त्रं प्रवर्तते इत्येव भाष्यकाराणामपि आशयः। अनयोः द्वयोः समानविषयत्वं भाष्यादिषु उक्तमिति एतावत्पर्यन्तं निरूपितम्। इदानीम् अनयोः द्वयोः समानविषयत्वं तदनन्तरकालिकैः वैयाकरणैरपि अङ्गीकृतम् इति प्रदर्श्यते। तदनन्तरकालिकैः वैयाकरणैः एवं परिभाषायाः स्वरूपं कृतमस्ति। उपसञ्जनिष्यमाणनिमित्तोऽप्यपवादः उपसञ्जातनिमित्तमपि उत्सर्गं बाधते इति परिभाषायाः स्वरूपम्। पूर्वोक्तयोः द्वयोः न्याययोः समाहारः नवीनैः कृतः। उपसञ्जनिष्यमाणं निमित्तं यस्य सः उपसञ्जनिष्यमाणनिमित्तः अन्यपदार्थः अत्र अपवादः भवति। उपसञ्जातं निमित्तं यस्य सः उपसञ्जातनिमित्तः अन्यपदार्थः अत्र उत्सर्गः। अपवादशास्त्रस्य सम्प्रति निमित्तं नास्ति, उत्सर्गशास्त्रस्य तु निमित्तम् अस्ति।
तथापि उपसंजनिष्यमाणनिमित्तः अपवादः उपसंजातनिमित्तम् उत्सर्गं बाधते इति नवीनाः पठन्ति इति ग्रन्थकर्तुः आशयः। अत्र दधति इत्यत्र धाझि इत्यवस्थायाम् उपसंजनिष्यमाणनिमित्तम् अपवादशास्त्रम् अदभ्यस्तात् इति शास्त्रम्। तस्य इदानीं प्रवृत्तियोग्यता नास्ति। उपसंजातनिमित्तम् उत्सर्गशास्त्रमस्ति झोन्तः इति। तदिदानीम् अत्र प्रवर्तेत, तथापि उत्सर्गशास्त्रं न प्रवर्तते। अदादेशः भवति दधति इति रूपं सिद्ध्यति इति। अत्र प्रकल्प्यचापवादविषयं तत उत्सर्गः प्रवर्तते इत्यस्य परिभाषायाः अर्थविवरणवेलायां प्रकल्प्य इति पदस्य कैयटाचार्यैः एवमर्थः वर्ण्यते। प्रकल्प्य अपवादशास्त्रस्य विषयकल्पना यथा भवति संभवति तथा उत्सर्गशास्त्रं कल्पयति इति। प्रकल्प्य इत्यस्य विद्यमान ल्यप्रत्ययस्य थालर्थकत्वं कैयटाचार्येण स्वीकृतम् इति भाति। अतः अपवादशास्त्रस्य विषयकल्पना यथा संभवति तथा उत्सर्गशास्त्रं कल्पयति। अपवादशास्त्रस्य विषयकल्पनां कृत्वा तथा उत्सर्गः प्रवर्तते। यथा तत्प्रवृत्त्यनन्तरम् उत्तरम् अपवादस्य प्रवृत्तिः स्यात् इति तेषाम् आशयः। एकम् उदाहरणमपि कैयटाचार्येण प्रदर्शितं। यथा न संप्रसारणे संप्रसारणम्। न संप्रसारणे संप्रसारणम् इति सूत्रेण संप्रसारणे परे पूर्वस्य यणः संप्रसारणं निषिद्धम्। यथा यूनः। यूनः इत्यत्र युवन् शब्दस्य द्वितीय बहुवचने शस् प्रत्ययः। युवन् शस्। शकारस्य लसक्वदत्थिते इत्यनेन इत्संज्ञायां लोपः भवति। युवन् अस् इति स्थिते इदानीम् अजादिप्रत्ययपरकत्वात् यचिभम् इत्यनेन भसंज्ञा भवति। यकारादिषु अजादिषु कप्रत्ययावधिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं भसंज्ञं स्यात् इति कथनात् अत्र भसंज्ञा अस्ति। भसंज्ञायाः सत्वात् स्वयुवमघो नाम तद्धिते इत्यनेन स्वेन् युवन् मघवन् एतेषां त्रयाणां भसंज्ञा अस्ति चेत् संप्रसारणं भवति तद्धितभिन्ने इत्युक्तम्। अत्र इदानीं संप्रसारणं कर्तव्यं। संप्रसारणं नाम इग्यणः संप्रसारणम्। एण् स्थाने प्रयुज्यमानः यः इक् सः संप्रसारणसंज्ञः स्यात् इति। इदानीं युवन् इत्यत्र यकारः एकः एण् अस्ति, वकारः अपरः एण् अस्ति। अनयोः द्वयोः इदानीं संप्रसारणं कस्य कर्तव्यम्? उभावपि संप्रसारणयोग्यौ। अतः कस्य संप्रसारणं कर्तव्यम् इति सन्देहे न संप्रसारणे संप्रसारणम् इति सूत्रेण परस्य यणः वकारस्य संप्रसारणं पूर्वं कृत्वा तदनन्तरं पूर्वं विद्यमानस्य यकारस्य अनेन सूत्रेण प्रतिषेधः। प्रतिषेधे सति यूनः इति रूपं सिद्ध्यति। अत्र अपवादशास्त्रस्य न संप्रसारणे संप्रसारणम् इत्यस्य
विषयकल्पनां कृत्वा कल्पनाकरणं नाम परस्येणः सम्प्रसारणं साधयित्वा तथा स्वयोमघो नाम तद्धिते इति सम्प्रसारणं प्रवर्तते इति कैयटाचार्येण समन्वयः कृतः। ग्रन्थकारः वदति कैयटोक्तं सुतराम् अयुक्तं भो, कारणं प्रकल्प्य चापवाद विषयं तत उत्सर्गः प्रवर्तते अभिनिविशते इत्युक्तं। तत्र ततः इत्यत्र तच्छब्दात् पंचम्यन्तात् तसिल् प्रत्ययः, पंचम्यन्ताद् विहित तसिल् प्रत्ययस्य प्रकारार्थकत्वं कैयटेन उच्यते। एवमेव उत्सर्गशब्दस्य विधिः इत्यर्थोऽपि तेन वर्ण्यते। एतद् उभयमपि अक्षरमर्यादया न लभ्यते। यदि कदाचित् तस्य मनसि काचित् भावना स्यात्, परन्तु अक्षरैः तादृशः अर्थः विद्यमानैः पदैः न लभ्यते इति अयं वदति। न सम्प्रसारणे सम्प्रसारणम् इति ज्ञापकात् अन्त्यस्येणः पूर्वं सम्प्रसारणम् इत्यर्थः भाष्यकारेण साधितः। यदि कैयटोक्तार्थः भाष्यकार अभिमतः तदा अनया परिभाषेव पूर्वस्य प्रतिषेधे सिद्धे ज्ञापकेन साधनस्य आवश्यकता नास्ति खलु। तावत्पर्यन्तं भाष्यकारः कुतः अनुधावति? अतः कैयटोक्तार्थः सुतरां भाष्य अनभिमतः इति ग्रन्थकर्तुः आशयः। परिभाषायाः अर्थान्तरं केचन वदन्ति, तदपि अयुक्तम् इति निराकरोति ग्रन्थकारः। तच्च अर्थान्तरं किमस्ति इति प्रथमतः परिशीलयामः। प्रकल्प्य चापवाद विषयं तत उत्सर्गो अभिनिविशते इति खलु परिभाषायाः स्वरूपं। तत्र ते एवं वदन्ति, अपवादशास्त्रस्य वाक्यार्थबोधं विना उत्सर्गशास्त्रस्य वाक्यार्थबोध एव न भवति भो इति वदन्ति। अतः प्रथमम् उत्सर्गशास्त्रं न प्रवर्तते, यतोहि तस्य वाक्यार्थबोध एव न जातः। अतः उत्सर्गशास्त्रं पूर्वं न प्रवर्तते। अपवादशास्त्रबोध अनन्तरम् इदानीम् उत्सर्गशास्त्रस्य वाक्यार्थबोधः भवति। अतः प्रथमतः उत्सर्गशास्त्रस्य प्रवृत्तिः वक्तुमेव न शक्यते। अतः उत्सर्गशास्त्रं न प्रवर्तते। अपवादशास्त्रवाक्यार्थबोधे जाते सति तदानीम् उत्सर्गशास्त्रवाक्यार्थबोधः भवति। अतः अपवादशास्त्र अविषये उत्सर्गशास्त्रं प्रवर्तते इति केचन परिभाषायाः अर्थं वर्णयन्ति। तदपि अयुक्तम् इति ग्रन्थकारः वदति। तत्र कारणम् उत्सर्गशास्त्रं यदस्ति तत्र उत्सर्गशास्त्रे पदानि सन्ति चेत् पदैः पदार्थबोधः जायते खलु। पदार्थबोधे जाते वाक्यार्थबोधः भवत्येव। उत्सर्गशास्त्रघटकैः पदैः पदार्थबोधे जाते तत्र वाक्यार्थबोधः न भवति इति वाक्यार्थबोध अभावे किं कारणं प्रदर्शनीयं? कारणाभावात् वाक्यार्थबोधः तत्र वारयितुं न शक्यते। अतः वाक्यार्थबोधः भवत्येव। किञ्च परिभाषायाम् अभिनिविशन्ते इति पदं वर्तते। अभिनिविशन्ते इति पदस्य ईदृशार्थकल्पने तत्पदस्य स्वारस्यमपि भज्येत। अतः तत्पदस्य अभिनिविशन्ते इत्यस्य बुद्ध्यारूढाः भवन्ति अथवा अभिनिविशते प्रवर्तते इत्यर्थो वा तत्र
वर्णनीयः इति पूर्वं विस्तरेण निरूपितञ्च। अतः अपवादवाक्यार्थबोधः उत्सर्गवाक्यार्थबोधः अपवादवाक्यार्थबोधाधीनः इति सुतरां वक्तुं न शक्यते इति ग्रन्थकर्तुः आशयः। केचन इदानीम् अन्यः कश्चित् विचारः वर्तते। इदानीम् उत्सर्गशास्त्रं प्राप्नोति, उत्सर्गशास्त्रं बाधित्वा अपवादशास्त्रं प्रवर्तते। कदाचित् अपवादशास्त्रं निषिद्धमस्ति, तादृशेषु स्थलेषु उत्सर्गशास्त्रं प्रवर्तते वा न वा इति एकः संशयः उदेति। तत्र एवमस्ति स्थितिः। इदानीम् एकं लक्ष्यं स्वीकुर्मः, वृक्षौ इति। वृक्ष इति प्रातिपदिकात् प्रथम द्विवचने औ प्रत्यये वृक्ष औ इति स्थिते अत्र वृद्धिरेचि इति सामान्यसूत्रेण उत्सर्गसूत्रेण वृद्धिः प्राप्नोति। वृद्धिं बाधित्वा प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः अपवादः अस्ति। अपवादत्वात् पूर्वसवर्णदीर्घः प्राप्नोति। पूर्वसवर्णदीर्घस्य नादिचि इत्यनेन निषेधः। अवर्णात् इचि परे न पूर्वसवर्णदीर्घः इति। वृक्षौ इत्यत्र वृक्ष औ इत्यत्र अवर्णः अस्ति, क्षकारोत्तरवर्ती अकारः। ततः परत्वेन इच् प्रत्याहारघटकः औकारः अस्ति। अतः नादिचि इति निषेधात् निषिद्धः अपवादशास्त्रम्। तर्हि इदानीम् अपवादे निषिद्धे उत्सर्गः न भवेत् खलु, यतोहि पूर्वम् उत्सर्गः प्राप्नोति, उत्सर्गं बाधित्वा अपवादः प्रवर्तते। अपवादस्य इदानीं निषेधेपि उत्सर्गः कथं प्रवर्तते? तथा चेत् वृक्षौ इति रूपं न सिद्ध्यति खलु इति चेत् तथा नास्ति भो। अपवादशास्त्रं निषिद्धं चेत् तदानीम् उत्सर्गशास्त्रं प्रवर्तत एव इति ग्रन्थकारः नागेशभट्टः वदति। तत्र न ममैव अयम् आशयः, एतत् सर्वं सूत्रकारस्यापि अस्ति। यथा सूत्रकारस्य निर्देशः अस्ति तौ सत् इति। तौ सत्, तौ शत्रुशानचौ सत्संज्ञौ स्तः इति शत्रुशानचोः सत्संज्ञाविधायकं सूत्रमिदं। तत्र तौ इति निर्देशः आचार्येण कृतः। तच्छब्दस्य प्रथमा विभक्ति द्विवचने औ प्रत्यये तद् औ इति स्थिते दकारस्य त्यदादीनामः इत्यनेन अत्वे अनन्तरम् अतोगुणे इत्यनेन पररूपे तदनन्तरं वृद्धिरेचि इत्यनेन वृद्धौ तौ इति रूपं कृतं। तत्रापि एवमेव स्थितिः अस्ति। ता औ इत्यवस्थायां वृद्धिरेचि इत्यनेन वृद्धिः प्राप्नोति, वृद्धिं बाधित्वा प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः प्राप्नोति। पूर्वसवर्णदीर्घस्य नादिचि इत्यनेन निषेधः। तर्हि पूर्वसवर्णदीर्घः निषिद्धश्चेत् यदि उत्सर्गशास्त्रं वृद्धिः न प्रवर्तते चेत् तौ इति निर्देशः कथं भवति? अतः तौ इति निर्देशं कर्तुः सूत्रकारस्य आशयः कः इति चेत् अपवादशास्त्रं निषिद्धं चेत् तदानीम् उत्सर्गशास्त्रं प्रवर्तत एव इति सूत्रकारनिर्देश एव अत्र प्रमाणम् अस्ति इति। इदानीं लोके कश्चित् न्यायः अस्ति, भ्रष्टावसरो न प्रवर्तते इति। भ्रष्टावसरः न प्रवर्तते, यस्य अवसरः भ्रष्टः नष्टः सः न प्रवर्तते इति न्यायः लोके अस्ति। अस्य न्यायस्य अयमर्थः, यद् अवसरे लब्धे यः प्रच्युतः अर्थात् वञ्चितः भवति सः सर्वदा वञ्चितः सन्नेव तिष्ठति इति। प्रकृते वृक्षौ इत्यत्र पूर्वसवर्णदीर्घेण वृद्धिः बाधिता, अतः पूर्वसवर्णदीर्घस्य निषेधेपि अपवादेन वञ्चितत्वात् अत्र वृद्धिः न स्यात्। तर्हि वृद्ध्यप्रवृत्तौ
तव् इति निर्देशोऽपि अनुपपन्नः। अतः अनेन तव् इति निर्देशेन भ्रष्टावसरन्यायः अत्र शास्त्रे नाश्रीयते इति निश्चीयते। न्यायोऽयं शास्त्रे न स्वीक्रियते इति विचारः युको गुणवृद्धि इति सूत्र भाष्येपि वर्तते इति तद्भाष्यमपि इदानीं प्रमाणत्वेन प्रदर्श्यते। तत्र हि सुजाते अश्वसूनृते इत्यत्र सुजाते इत्यत्र एकारः अस्ति, तस्य अश्वसूनृते इत्यत्र अकारः परत्वेन अस्ति। अतः एचोयवायावः इत्यनेन अयादेशः प्राप्नोति। तदपवादतया येङः पदान्तादति, पदान्तादेङः अतिपरे पूर्वरूपमेकादेशः स्यात् इत्यनेन पूर्वरूपं प्राप्नोति। पूर्वरूपस्य तस्य च नान्तः पादमव्यपरे इत्यनेन निषेधात् प्रकृतिभावः भवति। सुजाते अश्वसूनृते इत्येव। अत्र अपवादशास्त्रमस्ति पूर्वरूपशास्त्रं। पूर्वरूपस्य निषेधे सति एचोयवायावः इत्यनेन आयादेशः प्राप्नुयात्। अपवादः निषिद्धश्चेत् उत्सर्गः प्रवर्तताम् इति आशङ्क्य प्रकृत्यान्तः पादमव्यपरे इति पाठान्तरं कल्पयित्वा अयं प्रकृतिभावः पूर्वरूपस्य आयादीनाञ्च बाधकः भवति इति सिद्धान्तितम्। यदि भ्रष्टावसरन्यायः शास्त्रे स्वीक्रियेत तदा अनेनैव न्यायेन सिद्धे पाठान्तरं कल्पयित्वा बाध्यसामान्यचिन्तया पूर्वरूपवारणपर्यन्तानुधावनं व्यर्थं स्यात्। अनेन भ्रष्टावसरन्यायः शास्त्रे न स्वीक्रियते इति ज्ञायते। अस्तु, भ्रष्टावसरन्यायः अत्र न प्रवर्तते। देवदत्तहन्तृहतन्यायः अस्ति, स च न्यायः अत्र प्रवर्तते वा? देवदत्तहन्तृहतन्यायः नाम कः इति चेत् देवदत्तस्य हन्तरिहते देवदत्तस्य उन्मज्जनं न इति। कश्चित् देवदत्तं हन्ति, तस्य हनने यः देवदत्तं हन्ति तस्य हनने किं देवदत्तः उन्मज्जनं, देवदत्तस्य उन्मज्जनं, देवदत्तस्य पुनरुज्जीवनं भवति वा? यथा प्रकृते वृक्षौ इत्यादि स्थलेषु वृद्धिः प्राप्नोति, वृद्धिं हत्वा नाम बाधित्वा अत्र पूर्वसवर्णदीर्घः प्राप्नोति। पूर्वसवर्णदीर्घस्य नादिचि इत्यनेन हननेपि निषेधेपि उत्सर्गशास्त्रस्य वृद्धिरेचि इत्यस्य उन्मज्जनं कथम्? उन्मज्जनं न भवत्येव खलु। अतः अत्र अपवादशास्त्रं निषिद्धं चेदपि उत्सर्गशास्त्रं न प्रवर्तते एव देवदत्तहन्तृहतन्याये स्वीकारे। तर्हि देवदत्तहन्तृहतन्यायविरोधोऽपि जायते खलु इति चेत् तत्र एवमुच्यते, देवदत्तस्य हन्तरिहते देवदत्तस्य उन्मज्जनं न, सत्यमेव। परन्तु देवदत्तं हन्तुं कश्चित् उद्युक्तः, तदानीं तस्य हनने देवदत्तस्य उन्मज्जनम् अस्येव खलु। तद्वत् शास्त्रेपि वृक्षौ इत्यादि स्थलेषु वृद्धेः न हननं, वृद्धेः प्रसक्तिमात्रं, प्रसक्तस्य तस्य इदानीं वृद्धिः अत्र
आगन्तुम् उद्युक्तः भवति तदानीं पररूपं तत्र प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः तत्र आगन्तुम् उद्युक्तः भवति तदभ्यन्तरे तस्य नादिचीचनेन निषेधः। अतः एवम् अपवादस्य निषेधे सति उत्सर्गशास्त्रं तत्र सुरक्षितमस्ति। अतः उत्सर्गशास्त्रं तत्र प्रवर्तते। एवं रीत्या देवदत्तहन्तृहतन्यायः अत्र शास्त्रे स्वीक्रियते इति।